संभवास्यूतिभिः कया त्वन्न ऊत्या विप्रमन्दसे व्रेखन् कया स्तोत्रेभ्य आभरो इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुःपदे शन्नो मित्राः शंवरुणाः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमा शन्नो वाताः पवताग्नु शन्नस्तपतु सूर्याः शन्नाः कनिक्रदद्देवाः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः शग्गुरात्रिः प्रतिधीयताम् शन्न इन्द्राग्नी भवता मवोभिः शन्न इन्द्रावरुणारातव्या शन्न इन्द्रापूखण वाजसातो शमिन्द्रा सोमा सुविताय संजोः शन्नो देवी रभिष्टय आपो भवन्तु पीतये शंजो रविस्रवन्तु नः स्योना पृथिवीनो भवान्क्षरा निवेशनी यच्छानः शर्म सप्रथा आपो हिष्ठामयो भुवस्तान ऊर्जे दधातनो महेरणाय चक्षसे जो वा शिवतमो रसस्तस्य भाजयते हना उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथो आपो जनयथा च नः जौ शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधिः त्रेते ऋग्गुहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याञ्चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे त्रेते ऋग्गुहमाजोक्ते संऋषिजीव्या संयोक्ते संऋषिजीव्या सम्मो नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हे तया पावको अस्म्यभ्यग्गुं शिवो भव
नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यताः स्वाहा समीहसे यतो यताः समीहसे ततो नो अभयं कुरु शन्नाः कुरु प्रजाभ्यो भयन्नाः पशुभ्यः ॐ सुमित्रिया न आप ओखधयाः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् वेष्टिजं च वयं विखमाः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरतो पश्येम शरदाः शतं जीवेम शरदाः शतगुं शृणुयाम शरदाः शतं प्रब्रवाम शरदाः शतमदीनाः स्याम शरदाः शतं भूयश्च शरदाः शतावतो लक्ष्मीकान्तेश्वर महादेव की जय।